अथ वैदिकी अग्निहोत्रपद्धतिः। अथ आचमनम्। ॐ अमृतोपस्तरणमसि स्वाहा। ॐ अमृतापिधानमसि स्वाहा। ॐ सत्यं यशश्रीर्मयि श्रीः श्रयतां स्वाहा। अथ इन्द्रियस्पर्शः। ॐ वाङ्म आस्येस्तु। ॐ नसोर्मे प्राणोऽस्तु। ॐ अक्ष्णोर्मे चक्षुरस्तु। ॐ कर्णयोर्मे श्रोत्रमस्तु। ॐ बाह्वोर्मे बलमस्तु। ॐ ऊर्वोर्म ओजोऽस्तु। ॐ अरिष्टानि मेऽङ्गानि तनूस्तन्वा मे सह सन्तु। अधेश्वरस्तुतिप्रार्थनोपासना। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। ॐ य आत्मदा बलदा यस्य विश्व उपासदे प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। ॐ यः प्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य ईशे यस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। ॐ ये नद्यौरुग्रा पृथिवी च दृढा येन स्वस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीणाम्। ॐ स नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये धामन्नध्यैरयन्त। ॐ अग्नीनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्वस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। इतीश्वरस्तुतिप्रार्थनोपासनाः। अथ अग्निसमिन्धना। ॐ भूर्भुवस्व। अथ अग्निप्रज्वालनम्। ॐ भूर्भुवस्वर्द्यौरिव भूम्ना पृथिवीव वरिम्णा तस्यास्ते पृथिवि देवयजनि पृष्ठेऽग्निमन्नादमन्नाद्यायादधे। ॐ उद्बुध्यस्वाग्नि प्रतिजागृहि त्वमिष्टापूर्ते संसृजे धामयम् च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत। अथ समिदाधानम्। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेत्थवर्धय। चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ समिधाग्निम् दुवस्यत घृतैर्बोधयतातिथिम् आस्मिन् हव्या जुहोतन। ॐ सुसमिद्धाय शोचिषे घृतम् तीव्रम् जुहोतन अग्नये जातवेदसे स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचाय विष्ठ्य स्वाहा। इदमग्नयेऽङ्गिरसे इदन्न मम। अथ पञ्च घृताहुतयः। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। ॐ अयन्त इध्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेत्थवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदन्न मम। अथ जलप्रोक्षणम्। ॐ अदितेऽनुमन्यस्व। ॐ अनुमतेऽनुमन्यस्व। ॐ सरस्वत्यनुमन्यस्व। ॐ देवसवितः प्रसुवयज्ञम् प्रसुवयज्ञपतिम् भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वाचन्नः स्वदतु। अथ आघारावाज्यभागाहुतयः। ॐ अग्नये स्वाहा। इदमग्नये इदन्न मम। ॐ सोमाय स्वाहा। इदं सोमाय इदन्न मम। ॐ प्रजापतये स्वाहा। इदं प्रजापतये इदन्न मम। ॐ इन्द्राय स्वाहा। इदमिन्द्राय इदन्न मम। अथ प्रातःकालिकाहुतयः। ॐ सूर्यो ज्योतिर्ज्योतिः सूर्य स्वाहा। ॐ सूर्यो वर्चो ज्योतिर्वर्च स्वाहा। ॐ ॐ ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ॐ सजोर्देवेन सवित्रा सजोरुषसीन्द्रवत्या जुषाणः सूर्यो वेतु स्वाहा। अथ सायङ्कालिकाहुतयः। ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। ॐ अग्निर्वर्चो ज्योतिर्वर्च स्वाहा। ॐ स्वाहा। ॐ सजोर्देवेन सवित्रा सजोरात्र्यन्द्रवत्या जुषाणो अग्निर्वेतु स्वाहा। अथ व्याहृत्याहुतयः। ॐ भूरग्नये प्राणाय स्वाहा। इदमग्नये प्राणाय इदन्न मम। ॐ भुवर्वायवे पानाय स्वाहा। इदं वायवे पानाय इदन्न मम। ॐ स्वरादित्याय व्यानाय स्वाहा। इदमादित्याय व्यानाय इदन्न मम। ॐ भूर्भुवस्वरग्निवाय्वादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा। इदमग्निवाय्वादित्येभ्यः प्राणापानव्यानेभ्यः इदन्न मम। ॐ आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्वरों स्वाहा। ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्निमेधाविनं कुरु स्वाहा। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव स्वाहा। ॐ अग्नेनय सुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान् ते नम उक्तिं विधेम स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ। अथ स्विष्टकृताहुतिः। ॐ यदस्य कर्मणोत्यरीरिचं यद्वा न्यूनमिहाकरम् अग्निष्टत्स्विष्टकृद्विद्यात् सर्वं स्विष्टं सुहुतं करोतु मे। अग्नये स्विष्टकृते सुहुतहुते सर्वप्रायश्चित्ताहुतीनां कामानां समर्थयित्रे सर्वान्नः कामान् समर्थय स्वाहा। इदमग्नये स्विष्टकृते इदन्न मम। ॐ स्वाहा। इदं प्रजापतये इदन्न मम। अथ शान्तिमन्त्र। ॐ द्यौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः। वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ ईशेत्वोर्जेत्वा वायवस्तदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणा आप्यायध्वमग्नया इन्द्राय भागं प्रजावतिरनमीव यक्षमामावस्तेन ईशतमागशंसो ध्रुवा अस्मिन् गोपतौ स्यात् बहवीर्यजमानस्य पशून् पाहि स्वाहा। ॐ प्रत्युष्टं रक्षः प्रत्युष्टा आराधयो निष्टप्तं रक्षो निष्टप्ता आराधयः उरुवन्तरिक्ष्मन् भेमि स्वाहा। ॐ न तस्य मायया च न रिपुरीशितमर्तयः यो अग्नये ददाशः व्यदातये स्वाहा। ॐ अपत्यं वृजिनं रिपुंस्तेनमग्ने दुराधयं दविष्टमस्य सत्पते कृधि सुगं स्वाहा। ॐ सृष्टयग्ने नवस्य मे स्तोमस्य वीरविष्पते निमायिनस्तपसा रक्षसो दह स्वाहा। ॐ यथा इन्द्रभयामहे ततो नो अभयं कृधि मघवञ्चग्धि तव तन्न ऊतये विद्विषो विमृधो जहि स्वाहा। ॐ कदामर्तमराधसम्पदाक्षृम्पमिव स्फुरत् कदा नः शुश्रुवद्गिर इन्द्रो अङ्ग स्वाहा। ॐ त्वं हि शूरः सनिता चोदयो मनुषो रतं सहावान्दस्युमव्रतमोषः पात्रं न शोचिषा स्वाहा। ॐ मध्याद्याश्वः श्व इन्द्रत्रास्वपरे च नः विश्वा च नो जरित्रीं सत्पते अहादिव नक्तं च रक्षिषः स्वाहा। ॐ आन्त्राणि स्थालिर्मधुपिन्वमाना गुदाः पात्राणि सुदुगानधेनुः क्षेनस्य पत्थं न प्लीहा शचिभिरासन्दिनाभिरुधुरं न माता स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेधनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः स्वाहा। ॐ त्रयायुषं जमदग्नेः कश्यपस्य त्रयायुषं यद्धेवेषु त्रयायुषं तन्नो अस्तु त्रयायुषं स्वाहा। ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां भवमानि द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकं स्वाहा। ॐ मा प्रगामपतो वयं मा यज्ञादिन्द्रसोमिनः मान्तहस्तुर्नो अरातयः स्वाहा। ॐ ईशावास्यम् इदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीता मा गृधः कस्य स्विद्धनं स्वाहा। ॐ ईशावास्यम् इदं सर्वं यत्किञ्च जगत्यां जगत्तेन त्यक्तेन भुञ्जीता मा घृतः कस्य स्विद्धनं स्वाहा। ॐ कुर्वन्नेवेह कर्माणि जिजीविषे चतं समाः एवं त्वयि नान्यते तो अस्ति न कर्म लिप्यते नरे स्वाहा। ॐ कुर्वन्नेवेह कर्माणि जिजीविषे चतं समाः एवं त्वयि नान्यते तो अस्ति न कर्म लिप्यते नरे स्वाहा। ॐ हिरण्मयेन पात्रेण सत्यस्य अपिहितं मुखं योऽसावादित्तये पुरुषः सोऽसावहं। ॐ खं भ्रं स्वाहा। ॐ एतास्ते अग्ने समिदः त्वमिद्दाः समिद्भव आयुः अस्मासु देहि अमृतत्वम् आचार्याय स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। बोलो सच्चिदानंद भगवान की जय। बोल मेरे सत्य श्री योगेश्वर महाराज की जय। बोल मेरे श्री सद्गुरु महाराज की जय। After the completion of the Shanti Mantra, the short procedure is over. That is the recorded one. And after that, from Ishetva Jayatva, these are my regular mantras which our Acharya has taught us. So, this is like, whenever I do recording of my Agnihotra, after the Shanti Mantra is over, then I continue with the other Ved mantras. I just thought of recording and today. Thank you so much. Namaste. Om.